गुरुभ्यो नमो नमः। अद्य वयं सप्तमकक्षायाः द्वितीयपाठस्य प्रश्नोत्तरस्य विषये पठिष्यामः। येषु सर्वप्रथममस्ति एकपदेन उत्तरतः, अर्थात् निम्नलिखितानां प्रश्नानाम् उत्तराणि एकपदेन दत्तानि, एकपदेन दातव्यानि। सर्वप्रथममस्ति कुर्मस्य किं नाम आसीत्। यथा भवन्तः द्रष्टुं शक्नुवन्ति यत् कुर्मस्य किं नाम आसीत्, अर्थात् कच्छपस्य नाम किम् आसीत्। भवन्तः द्रष्टुं शक्नुवन्ति अत्र यत् मित्रमेक कुर्म कम्बुग्रीव नाम अस्ति। भवान् अत्र द्रष्टुं शक्नोति कम्बुग्रीव नाम, तयोः मित्रम् एकः कुर्म, अर्थात् संकटविकटो नामको हंसौ अस्ति, तस्य एकं मित्रम् आसीत् यस्य नाम कम्बुग्रीव आसीत्। अर्थात् वयम् अत्र अस्य उत्तरं लेखितुं शक्नुमः यत् कुर्मस्य नाम कम्बुग्रीव आसीत्। कम्बुग्रीव अस्तु, भवन्तः द्रष्टुं शक्नुवन्ति। तत्पश्चात् अस्ति अस्तु, तत्पश्चात् अस्ति सरस्तीरे के आगच्छन्, अर्थात् सरोवरस्य तीरे के आगच्छन्। भवन्तः अत्र द्रष्टुं शक्नुवन्ति यत् एकदा धीवरा तत्र आगच्छन्, अर्थात् सरस्तीरे आगच्छन्। अस्तु, तर्हि सरस्तीरे के आगच्छन्, अस्य उत्तरं भविष्यति धीवरा। के आगच्छन्, तर्हि धीवरा आगच्छन्। तत्पश्चात् अस्ति कुर्मः केन मार्गेण अन्यत्र गन्तुम् इच्छति। कुर्मः केन मार्गेण, अत्र पश्यतु, यदा हंसौ पृच्छतः यत् भवान् कथं गमिष्यति, तर्हि कच्छपः उत्तरं ददाति यत् अहं भवद्भ्यां सह, अत्र पश्यतु, भवद्भ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि, अर्थात् कच्छपः आकाशमार्गेण अन्यत्र गन्तुम् इच्छति। अस्तु, पश्यतु, केन मार्गेण अन्यत्र गन्तुम् इच्छति, तर्हि अस्य उत्तरं किं भविष्यति, आकाशमार्गेण। आकाशमार्गे मार्गेण। अस्तु, तृतीयमस्ति लम्बमानं कूर्मं दृष्ट्वा के अधावन्। अत्र पश्यतु, अत्र अस्ति लम्बमानं कूर्मं दृष्ट्वा गोपालकः
अस्ति गोपालका अधावन्, अर्थात् अन्यमपि एकं पुस्तकम् अस्ति यस्मिन् मध्ये अस्ति पौरा, यस्मिन् मध्ये पौरा लिखितम् अस्ति। तर्हि अस्य उत्तरं यस्य यादृशं पुस्तकम् अस्ति तादृशमेव भविष्यति। अत्र तु गोपालकः अस्ति, अस्तु, अर्थात् अत्र अस्य उत्तरं गोपालकः भविष्यति। अन्यत्र अत्र अस्य उत्तरम् अस्ति पौरा। अस्य अर्थमपि समान एव भवति, परन्तु पुस्तके लिखितम् अस्ति यतः अत्र अस्ति। तत्पश्चात् अस्ति अधोलिखितानि लिखितवाक्यानि कः कं प्रति कथयति इति लिखतः। अर्थात् अधोलिखितानि ये वाक्यानि सन्ति कः कं प्रति कथयति। सर्वप्रथमम् अस्ति अहं भवद्भ्यां सह आकाशमार्गेण गन्तुम् इच्छामि। यदि भवान् कथां पठिष्यति तर्हि ज्ञास्यति यत् कः वदति, कच्छपः वदति, अर्थात् कुर्मः वदति यत् अहं भवद्भ्याम्, अर्थात् हंसौ वदति यद् अहं भवद्भ्यां सह अन्यत्र गन्तुम् इच्छामि। अस्तु, तत्पश्चात् अस्ति अत्र कः उपायः, अर्थात् कः वदति एतादृशं वाक्यम्, अत्र कः उपायः। तर्हि यदा कच्छपः उक्तवान् तदा तस्य प्रत्युत्तरे हंसौ उक्तवान्। कः उक्तवान्? हंसौ, यत् अत्र कः उपायः। कम् उक्तवान्? तर्हि कुर्मम् उक्तवान्। अस्तु, तत्पश्चात् अस्ति अत्र विसर्गः भविष्यति कुर्मः मध्ये। अहम् उत्तरं न दास्यामि। एषः कः वदति? अहम् उत्तरं न दास्यामि। यदा हंसौ उक्तवान् यत् भवान् यदि उत्तरं दास्यति तर्हि तु भूमौ पतिष्यति, भूमौ पतित्वा मरिष्यति च। तर्हि कुर्मः उक्तवान् यत् अहं न वदिष्यामि, अर्थात् अहम् उत्तरं न दास्यामि। तर्हि कः उक्तवान्? कुर्मः। कम् उक्तवान्? हंसौ उक्तवान्। कम् उक्तवान्? हंसौ। पश्यतु अग्रे अस्ति यूयं भस्म खादत। यूयं भस्म खादत। यदा गोपालकाः उक्तवन्तः यत् यदि कुर्मः भूमौ पतिष्यति तर्हि अहं तु खादिष्यामि। एकः उक्तवान् यत् अत्रैव खादिष्यामि, अन्यः उक्तवान् यत् अहं तु सरस्तीरे गत्वा खादिष्यामि, अन्यः उक्तवान् यत् अहं तु गृहं नीत्वा खादिष्यामि। तान् श्रुत्वा कः वदिष्यति? कुर्मः वदिष्यति यत् यूयं भस्म खादत। कः उक्तवान्? कुर्मः उक्तवान् यत् यूयं भस्म खादत। कं? गोपालकान्। गोपालकान्। कम् उक्तवान्? गोपालकान् उक्तवान्। अस्तु, तत्पश्चात् किमस्ति? हंसभ्यां मञ्जूषातः क्रियापदं चित्वा वाक्यानि पूर्यत। अस्तु, सर्वप्रथमम् अस्ति हंसभ्यां सह कुर्मोऽपि
कुर्मः अपि अत्र किमस्ति, कुर्मः एकवचनम् अस्ति। अस्तु, तर्हि किं भविष्यति अत्र, वाक्ये अपि अस्ति, पश्यतु। हंसाभ्यां सह कुर्मोऽपि किमस्ति अत्र, पश्यतु, उड्डीयते। अस्तु, अत्र किमस्ति, उड्डीयते, अर्थात् अस्य उत्तरं किं भविष्यति, उड्डीयते। अस्य उत्तरं भविष्यति उड्डीयते। अस्तु, तत्पश्चात् अस्ति अहं किञ्चित् अपि न, कः वदिष्यति, कुर्मः वदिष्यति, उक्तवान् यत् अहं किञ्चिदपि न वदिष्यामि। अत्र पश्यतु, अत्र अस्ति, यदा हंसौ उक्तवन्तौ यत् भवान् वदिष्यति, तर्हि सः उक्तवान्, पश्यतु अत्र, किमहं मूर्खः, उत्तरं न दास्यामि। अत्र पश्यतु, किञ्चिदपि न वदिष्यामि, कः उक्तवान्, किं भविष्यति अत्र, वदिष्यामि। अस्तु, तत्पश्चात् अस्ति यः हितकामानां सुहृदां वाक्यं न अभिनन्दति। पश्यतु, अत्र अस्ति अन्ते, न अभिनन्दति, तर्हि अस्य उत्तरं किं भविष्यति, अभिनन्दति। अभिनन्दति। अस्तु, तत्पश्चात् अस्ति एकः कुर्मः अपि तत्रैव, एकः कुर्मः अपि तत्रैव प्रतिवसति स्म। द्वितीयं वाक्यमस्ति वा तृतीयं वाक्यमस्ति, एकः कुर्मः अपि तत्रैव प्रतिवसति स्म। अत्र भवन्तः द्रष्टुं शक्नुवन्ति, प्रतिवसति स्म, अर्थात् अस्य उत्तरं भविष्यति प्रतिवसति स्म। किं भविष्यति, प्रतिवसति स्म। अस्तु, अहम् आकाशमार्गेण अन्यत्र गन्तुम् तुमुन् प्रत्ययेन सह किं भविष्यति, इच्छ धातोः प्रयोगं भविष्यति, अर्थात् अत्र किं भविष्यति, इच्छामि। अस्तु, तत्र पश्चात् शेषः किम् अभवत्, भक्षिष्यामः, अर्थात् अस्य उत्तरं भविष्यति भक्षिष्यामः। अस्तु, अग्रे गच्छामः। पूर्णवाक्येन उत्तरतः, कच्छपः कुत्र गन्तुम् इच्छति। प्रथमं प्रश्नम् अस्ति, कुत्र गन्तुम् इच्छति। अस्तु, अत्र आगच्छतु, कच्छपः किम् उक्तवान्, यत्र अहं भवद्भ्यां सह
अन्यत्र गन्तुम् इच्छामि। अर्थात कच्छपः कुत्र गन्तुम् इच्छति? कच्छपः अन्यत्र गन्तुम् इच्छति। अर्थात अस्य उत्तरं किं भविष्यति? पूर्णं तथैव भविष्यति, केवलं कुत्र इत्यस्य स्थाने किं भविष्यति? अन्यत्र। अस्तु, कच्छपः अन्यत्र गन्तुम् इच्छति। तत्पश्चात् अस्ति कच्छपः कम् उपायं वदति। कच्छपः उपायं कं वदति? तत्र तु हंसौ एव स्तः। किम्? अत्र पश्यतु, हंसौ अवदताम् अत्र कः उपायः? तर्हि कच्छपः वदति, कं प्रति वदति? हंसौ प्रति वदति। कौ प्रति? हंसौ प्रति। अर्थात अत्र कम् इत्यस्य स्थाने किं भविष्यति? हंसौ। अस्तु, अग्रे चलामः। अग्रे किमस्ति? लम्बमानं कुर्मं दृष्ट्वा गोपालकः किम् अवदन्। अर्थात लम्बमानं यः कुर्मः आसीत् लम्बमानः, तं दृष्ट्वा गोपालकः किम् अवदन्? गोपालकः किम् उक्तवान्? अत्र पश्यतु, अत्र अस्ति गोपालकः पश्चात् अधावन् अवदन् च हंहो महदाश्चर्यम्। अर्थात भवान् लेखितुं शक्नोति गोपालकः अवदन् लम्बमानं कुर्मं दृष्ट्वा गोपालकः। अत्र पर्यन्तं पश्यतु, लम्बमानं कुर्मं दृष्ट्वा गोपालकः अवदन्। ठीक है। तत्पश्चात् डैश इति दत्वा भवान् लेखिष्यति हंहो महदाश्चर्यं हंसाभ्यां सह कुर्मोऽपि उड्डीयते। पूर्णं वाक्यं लेखनीयम्। तत्पश्चात् अस्ति कुर्मः मित्रयोः वचनं विस्मृत्य किम् अवदत्। अत्र पश्यतु, कुर्मः किम् अवदत्? कुर्मः, अत्र पश्यतु, इतः परं लेखनीयम्। कुर्मः मित्रयोः दत्तं वचनं विस्मृत्य कोपेन अवदत् यूयं भस्म खादत। अस्तु, तत्पश्चात् अस्ति घटनाकर्मानुसारं वाक्यानि लिखत। सर्वप्रथमं किं भविष्यति? कुर्मः हंसौ च एकस्मिन् सरोवरे निवसति स्म। अस्तु, केचित् धियवरा सरस्तीरे आगच्छन्। अस्तु, कुर्मः अन्यत्र गन्तुम् इच्छति। तृतीयं। तत्पश्चात् अस्ति कुर्मः हंसयोः सहायतया आकाशमार्गेण अगच्छत्। चतुर्थं। तत्पश्चात् भविष्यति लम्बमानं कुर्मं दृष्ट्वा गोपालकः अधावन्। अस्तु, क्षम्यताम्। तृतीयं भविष्यति यत्र वयं स्वः मत्स्यकुर्मादिनः इति धीवरा अकथयन्। तत्पश्चात् चतुर्थं भविष्यति कुर्मः अन्यत्र गन्तुम् इच्छति। चतुर्थ। पंचमं भविष्यति कुर्मः हंसयोः सहायतया आकाशमार्गेण अगच्छत्। तत्पश्चात् भविष्यति गोपालकः
लम्बमानं कूर्मं दृष्ट्वा गोपालकः अधावन्। षष्ठम्। अस्तु, सप्तमं किं भविष्यति? गोपालकः अकथयन् वयं पतितं कूर्मं खादिष्यामः। तत्पश्चात् अष्टमं भविष्यति कूर्मः आकाशात् पतितः गोपालकैः मारितश्च। अस्तु, तत्पश्चात् अस्ति मञ्जूषातः पदानि चित्वा रिक्तस्थानानि पूरयेत्। पश्यतु, एकस्य वृक्षस्य शाखासु अनेके काकाः वसन्ति स्म। अस्तु, तस्य वृक्षस्य एकः सर्पः अपि अवसत्। वृक्षस्य सर्पः कुत्र वसति? बिले। तर्हि बिलः कुत्र भवितुमर्हति? वृक्षस्य अधः, न तु उपरि। अर्थात् अत्र किं भविष्यति? अधः। अस्तु, काकानाम् अनुपस्थितौ काकानां शिशून् खादति स्म। कः खादति स्म? सर्पः। अस्तु, तत्पश्चात् अस्ति काकाः किम् आसन्? यदि कस्यापि पुत्रः कोऽपि खादिष्यति तर्हि पितुः अथवा मातुः स्थितिः कीदृशी भविष्यति? ते दुःखिताः भविष्यन्ति। अर्थात् काकाः अपि दुःखिताः आसन्। अस्तु, तत्पश्चात् पश्यतु, तेषु एकः कीदृशः काका? वृद्धः। तेषु वृद्धः। यतोहि अत्र काकस्य विशेषणं भविष्यति। पश्यतु, जलाशयं वृक्षस्य येषु कोऽपि काकस्य विशेषणं नास्ति। काकः उपायम्, अब उपायं किं भवति? अचिन्तयत्, अर्थात् चिन्तनं कृतवान्। कः? वृद्धः। अचिन्तयत्। अस्तु, तत्पश्चात् अस्ति वृक्षस्य जलाशयः आसीत्। वृक्षस्य जलाशयः कुत्र आसीत्? समीपे। अत्र पश्यतु, अस्मिन् मध्ये अचिन्तयन् अभवत्, वृद्धः अभवत्, दुःखिता अभवत्। अस्तु, अस्तु, अत्र अधः नास्ति, क्षम्यताम्। अत्र किं भविष्यति? कोटरे। अस्तु, इदानीं पश्यतु, कोटरे अपि अभवत्, समीपे अपि अभवत्। तर्हि शेषं किम् अस्ति इदानीं? जलाशयं वृक्षस्य सर्पः आदाय। सर्पः अपि अभवत् अत्रैव। सर्पः अपि अभवत्। तर्हि शेषं किम् अस्ति? जलाशयम् अस्ति, वृक्षस्य अस्ति, आदाय अस्ति। अस्तु, अत्र किं भविष्यति? वृक्षस्य समीपे। अस्तु, अग्रे गच्छतु। तत्र एका राजकुमारी स्नातुम् आगच्छति। स्नातुं कुत्र गमिष्यति?
पश्यतु अत्र किम् अस्ति जलाशयं स्नानार्थं तु जलाशयम् एव गमिष्यति न यतोहि स्नानं तु जलाशये एव भविष्यति अत्र किम् आगमिष्यति जलाशयम् जलाशयम् अस्तु तत्पश्चात् अस्ति शिलायां स्थितः तस्य आभरणम् आभरणं किं करोति स पश्यतु अत्र जलाशयम् अपि अभवत् शेषं किम् अस्ति वृक्षस्य आदाय च अर्थात् अत्र किं भविष्यति आभरणं नीत्वा न गृहीत्वा तर्हि आदाय अब शेषं किम् अभवत् वृक्षस्य पश्यतु इदानीं कथा पूर्णा जाता वृक्षस्य समीपम् अगच्छन् तत्र ते तं सर्पं च अमारयन् अतः एव उक्तम् उपायेन सर्वं सिद्ध्यति अस्तु इदानीं पूर्णम् अभवत् सर्वेभ्यो नमो नमः।